भ्यो नमो नमः नमस्ते नमस्कारः। अहं सदाबहार चिंटू अस्मि। आए संस्कृत बोलना सीखे कार्यक्रमस्य सदस्य अस्मि। तर्हि अद्य संस्कृतवार्तालापं संस्कृतभाषया अहं कर्तुम् इच्छामि। तर्हि मम पुरतः अनेकाः जनाः सन्ति। तर्हि कः इच्छति प्रथमवारं वार्तां कर्तुं मया सह? आरम्भं करोमि अहम्। आम्, नमो नमः महोदय। नमो नमः महोदय। कथम् अस्ति भवती? अहं सम्यक् अस्मि। भवान् कथम् अस्ति? अहमपि सम्यक् अस्मि। भवती किं करोति? अहं अन्तर्जालीय मध्ये भवान् सह वार्तालापं करोमि। भवता सह? केन सह? भव भवता। भवतः सह वार्तालापं करोमि। भवती अपि पृच्छतु। भवान् कथम् अस्ति? अहं तु सम्यक् अस्मि। अधुना भवान् अधुना अधुना भवान् किं भवत्या किं करोति? करो भवान् किं करोति? अधुना अहं भवत्या सह वार्तालापं करोमि। तर्हि अग्रे महोदय, भवती कस्मिन् वर्गे पठति इदानीं? अहं शिक्षाशास्त्री वर्गस्य पठामि। वर्गे पठति न? आं महोदय। अहं तु शास्त्री चतुर्थ सेमेस्टरस्य परीक्षां दत्तवान्। पञ्चम सेमेस्टरे पठामि। मम महाविद्यालयस्य नाम राजकीयसंस्कृतमहाविद्यालयः काजीपुरं पाटलिपुत्रमस्ति। जानाति भवती? आं महोदय। भवत्याः विषयः कः अस्ति महोदय? मम विषयः संस्कृत हिंदी अस्ति। संस्कृत हिंदी च अस्ति। साहित्यमपि भवती पठितवती न? आं महोदय। भवती साहित्यमपि पठितवती न? आं महोदय। अहं साहित्यम् अपि पठामि। और भवती तो भवती विद्यालयं छात्रान् अपि पाठयति? आं महोदय। अहं विद्यालयं छात्राः छात्रान् पाठयामि। अस्तु। कस्मिन् वर्गस्य छात्रान् पाठयति? अहं षट् वर्गस्य 10 वर्गपर्यन्तं छात्राः पाठयामि। अस्तु, तर्हि तो बहु सम्यक् भवान् महोदय। आम्, महोदय भवान् कुत्र अस्ति? इदानीं तु अहं गृहे अस्मि। भवान् भवतः महाविद्यालय अवकाशम् अस्ति महोदय। आम्, मम महाविद्यालये अवकाशं चलति इदानीं। कति दिनानि महोदय? 1 मास भवति महोदय। महोदय भवत्याः विद्यालये अष्टमी प्रतिपदा अवकाशं वर्तते। न महोदय, एकः शब्दः भवती प्रयोगं करोतु भवत्या, तर्हि अहं भवान् अस्मि। भवान् आं महोदय क्षम्यता। भवान् अत्रैव भवतः प्रयोगं करणीयम्। अस्तु, तर्हि भवती उक्तवती भवत्या, तर्हि भवत्या महिलायाः कृते भवति न? आं पुरुषस्य महोदय। कृते आं भवति। महोदय। भवतः भवत्याः महाविद्यालये भवतः अष्टमी प्रतिपदा अवकाशं चलति इति भवत्याः प्रश्नमस्ति। तर्हि मम उत्तरं आं किमस्ति? महोदय। मम महाविद्यालये अष्टमी प्रतिपदा तु भवति एव, परन्तु इदानीं ग्रीष्म अवकाशः अस्ति। आं महोदय। भोजनम् अपचत्? आं महोदय। अहं भोजनं पचामि। भोजने किं किं सन्ति? भोजने रोटिकां, सूपं, शाकम्, अवलेहम् अस्ति।
ओदनं च नास्ति। सन्ति च ओदनं सन्ति न महोदय सायं रात्रिकाले ओदनं न पचामि अहम्। महोदय, यदि ओदनं न पचति तर्हि सूपं किं करोति? रोटिकां सह खादामि। रोटिका सह सूपं खादति, अस्तु तर्हि सम्यक्। भवत्याः गृहे कति जनाः सन्ति महोदय? मम गृहे 9 जनाः सन्ति। भवती कुत्र निवसति? अहं जहानाबाद मण्डले देवस्थू ग्रामस्य निवसामि। ग्रामे निवसति न? ग्रामे निवसति। आम्, ग्रामे निवसामि। एकदा भवत्या सह अहं वार्तां कृतवान्, तर्हि भवती उक्तवती कि अहं तु पाटलिपुत्रे निवसामि। आं महोदय, अहं पाटलिपुत्रतः देवस्थू ग्रामे आगच्छामि। अच्छा, इदानीं भवती ग्रामे अस्ति न? आं महोदय। अस्तु, तर्हि भवत्याः ग्रामस्य नाम किम् उक्तवती? मम ग्रामस्य नाम देवस्थू ग्रामस्य अस्ति। ग्रामः अस्ति, कस्मिन् प्रान्ते अस्ति? बिहार प्रान्ते अस्ति। बिहारस्य राजधानी कुत्र अस्ति? बिहारस्य राजधानी पाटलिपुत्र अस्ति। अस्तु, तर्हि अग्रे वदतु। भवत्याः ग्रामे अपि ग्रीष्म ऋतुः अस्ति, केवलं आं पाटलिपुत्रे अस्ति? महोदय, न महोदय, मम ग्रामस्य अपि ग्रीष्म ऋतुः अस्ति। अस्तु, तर्हि चिन्ता न करणीया महोदय। इदानीं मम पार्श्वे एका दूरवाणीम् आगच्छति, तर्हि अहं पुनः आगामि समये वार्तां करिष्यामि। धन्यवादः। धन्यवाद धन्यवाद महोदय। अग्रे अहम् इच्छामि वार्ताम् अनिल महोदयेन सह वार्ताम् इच्छामि। महोदय, हाँ महोदय। भवतः कैमरा सम्यक् नास्ति, किञ्चित् उद्घाटयतु। आम्, सम्यक् महोदय। एतेन प्रकारेण आम् आम्, अति सम्यक् रूपेण भवतः चित्रं पश्यामि। कथम् अस्ति महोदय? महोदय अहं सम्यक् अस्मि महोदय। भव भव भवान्? भवान् कथम् अस्ति? अहम् अपि सम्यक् अस्मि महोदय। भवान् किं करोति? अधुना अहं तु भवतः सह वार्तालापं करोमि। अहमपि भवता सह वार्तां करोमि वा सम्यक् वार्तालापं। महोदय। भवान् कः अस्ति? अहं तु छात्रः अस्मि। भवान् कः अस्ति? अहम् एकः सेवानिवृत्त सैनिकः अस्मि। अहं छात्रः अस्मि, तर्हि अहं पठामि। भवान् सेवानिवृत्त सैनिकः अस्ति, तर्हि भवान् किं करोति? अहं विश्रामं करोमि। भवान् विश्रामं करोति। सेवानिवृत्तं किं? सेवानिवृत्तं मीन्स् विश्राम। अस्तु, तर्हि भोजनम् अभवत् वा न अभवत्? न महोदय, भोजनं न अभवत्। प्रातः कति वादने भवान् जागरणं करोति प्रतिदिनं? प्रातः प्रतिदिनं 3तः 4 वादनपर्यन्तम् अहं जागरणं करोमि। भवान् कस्मिन् प्रान्ते निवसति महोदय? अहं गुजरात प्रान्ते निवसामि महोदय। अहं तु बिहार प्रान्ते निवसामि, भवान् जानाति। आम् आम् आम्। परन्तु अहं जानामि कि भवतः ग्रामः अपि बिहार प्रान्ते अस्ति। आम् आम्। मम गृहे बिहार प्रान्ते मुंगेर मण्डले अस्ति। एकः न्यूनग्रामः अस्ति, ललियाडी, तत् वर्तते महोदय। यदि आगच्छतु बिहारे, मौसम सम्यक् अस्ति इदानीं। मौसम बहवः सम्यक् अस्ति महोदय। आगच्छतु। अधुना गुजरात प्रान्ते मौसम बहवः उष्ण वर्तते। गुजरात प्रदेशे अपि? आम् आम् आम्, उष्ण वर्तते महोदय। बिहार प्रान्तस्य मौसम अधुना सम्यक् वर्तते महोदय। महोदय, वातानुकूलित वर्तते महोदय। अहं जानामि, यदि आम्। स्वग्रामे ग्रीष्म ऋतुः अस्ति, तर्हि कुत्रापि न गमनीयम्।
यदि विहारे सम्यक् अस्ति तर्हि गुजराते सम्यक् अस्ति, यदि विहारे सम्यक् नास्ति तर्हि गुजराते अपि सम्यक् न। तर्हि महोदय आम् वदतु, अद्य भवान् दूरवाणीं न कृतवान् मया समीपे? अद्य अहं दूरवाणी न कृतवान्। अद्य अहं स्वल्पः व्यस्तः अभवत्। अभवम्। अद्य दशमवर्गस्य छात्रान् भवान् पाठितवान् न? आम् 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 छात्रा पाठितवान्। कति छात्राः आगतवन्तः? एक छात्र महोदय, कः एक आगतवान्? छात्र आदित्य आदित्य एक छात्र अस्ति। अस्तु, चिन्ता न करणीया महोदय। एकस्य पार्श्वे दूरवाणीम् इदानीं नास्ति, एकस्य पिता दूरवाणीं नीत्वा अन्यत्र गतवान्। समस्या सम्यक् समस्या वर्तते महोदय। चिन्ता न करणीया महोदय। विद्यार्थी पार्श्वे बहवः समस्या वर्तते। तर्हि किं किं चलति इदानीं महोदय? किं किम् अधुना ग्रीष्मकाले वर्तते, तर्हि अहं प्रातःकाले भ्रमणं करोमि। तदनन्तरम् अहं कति होरा भ्रमणं करोति? कति होरा? एक होरा भ्रमणं करोमि। तदनन्तरम् अहं स्वल्प आपणं कार्यम् अपि करोमि। आगत्वा अहं स्नानं ध्यानम् अपि करोमि। तदनन्तरम् अहं भोजनं कृत्वा अल्पाहारं करोमि वा भोजनं करोमि। अहं तु अल्पाहारं न करोमि महोदय। कारणं यत् अस्ति, अहं बिहारी अस्मि। तर्हि बिहारी एकदा भोजनं करोति 10 वादने वा 9 वादने भोजनं भवति। भवान् जवान् वर्तते, अहं वयस्कः वर्तते, तर्हि मम भोजन त्रयवारम् आवश्यकं वर्तते। किम् अहं स्वल्प खादामि तर्हि त्रिवारम् आवश्यकं वर्तते। तर्हि अहमपि त्रिवारं खादामि महोदय, परन्तु प्रातःकाले अहम् अल्पाहारं न करोमि। चायम् इच्छामि, यदि मिलिष्यति तर्हि अपि सम्यक्, न यदि मिलिष्यति तर्हि अपि सम्यक्। परन्तु 9 वादने वा 10 वादने भोजनं करोमि, पुनः 1 वा 2 वादने भोजनं चलति, रात्रिकाले अपि चलति। तर्हि कक्षाम् इदानीम् अस्ति, कक्षां समाप्तं कृत्वा अहं किं करोमि? तर्हि भोजनं करोमि। 10 वादनं भोजनम् अहमपि कृतवान् विद्यार्थी काले। तत्समये अहं 10 वादनं भोजनं करोमि। 10 न 9:30 वादने भोजनं करोमि। तदनन्तरम् अहं विद्यालयं गच्छति। तदनन्तरं सायंकालं 5:15 4:15 वा 5:15 अहं गृहम् आगच्छामि। तर्हि अहम् अल्पाहारं शवेन खादामि। तदनन्तरम् अहं कन्दुकं क्रीडामि। रात्रिकाले तदनन्तरम् अहं भोजनं करोमि। एतेन प्रकारे अहं 2 वारं भोजनं करिष्यामि तत्समये। बाल्यकाले भवान् कति होरा पठन पाठनं करोति, यानी पठति कति होरा महोदय? बाल्यकाले विद्यालय मध्ये अहं 10 वादनतः 4 वादनपर्यन्तं पठामि। तदनन्तरं सन्ध्याकाल गृहे हुर्रा अहं वदामि। गृहे 7:00 9:00 अहं पठामि। तदनन्तरम् अहं भोजनं करोमि, शयनं करोमि। आमाम्। प्रश्नः अस्ति, तर्हि भवान् अपि पृच्छतु, चिन्ता न करणीया महोदय। भवान् अहं पृच्छामि।
भवान् कतिवादने प्रातःकाले पाठनं कार्यं करोमि, पठन पाठन कार्यक्रम करोमि करोति, प्रातःकाले तो महोदय अहं पाठनं न करोमि। पादोनपञ्चवादने जागरणं करोमि वा उत्तिष्ठामि। आम् तदनन्तरं नित्यक्रियां भवति, स्नानं भवति, अल्पाहारं भवति वा न भवति, चायं भवति तर्हि सम्यक् न भवति। 8:30तः 9:00पर्यन्तम् अहं पाठयामि 10मवर्गस्य छात्रान्, 9मवर्गस्य छात्रान्। आम् तदनन्तरं गृहम् आगत्य भोजनं करोमि। भोजनं कृत्वा यदि महाविद्यालयम् अस्ति तर्हि महाविद्यालयं गच्छामि। इदानीं तु महाविद्यालयः नास्ति तर्हि गृहे किञ्चित् किञ्चित् कार्यं करोमि महोदय। यदि पठन पाठन कार्यं चलति, यथा सम्भाषणस्य कृते केन प्रकारेण सिलेबस् भवति, विषयः भवति, मया कृते यानी मम कृते केन प्रकारेण विषयः अस्ति, तर्हि पठामि महोदय, चिन्तनं करोमि। आम् सायंकाले अपि वर्गः चलति तर्हि एकः वर्गः तु अस्ति महोदय, 10मवर्गस्य छात्रान् पाठयामि। अन्तर्जालेन माध्यमेन 7:30तः 8:00पर्यन्तम् एका कक्षा अस्ति। तस्य इदानीं पाठयति तत्रैव भवान् पाठयति तत्रैव, तर्हि मम पार्श्वे अवकाशः मिलिष्यति। तदनन्तरं 8:30तः 9:30पर्यन्तं संस्कृत बोलना सीखे कार्यक्रमस्य कंठे कंठे संस्कृतं चलति। तर्हि समयः अभावः वर्तते, परन्तु कार्यं सम्यक् भवति। बहवः सम्यक् वर्तते महोदय, भवान् बहवः व्यस्त वर्तते, भवान् बहवः परिश्रमः अपि करोति धन्यवादः। इति सम्यक् महोदय, धन्यवादः। अग्रे इच्छामि अहं गोपाल महोदय। महोदय अस्तु महोदय, नमो नमः। नमो नमः। कथम् अस्ति भवान्? अहं सम्यक् अस्मि, भवान् कथम् अस्ति? अहमपि सम्यक् अस्मि। किं करोति भवान्? अहं भवान् संग वार्तां करोमि। भवता सह? केन सह? भवता सह? भवता संग संग न महोदय, सह। सह इति सह हाँ, भवता सह भवता सह वार्तां करोमि। अस्तु, बहु सम्यक् महोदय। अहं भवता सह वार्तां पूर्वमपि कृतवान् महोदय। जानामि, समयः 4:00 वा 4:30 अहं भवतः समीपे दूरवाणीं कृतवान्। अस्तु महोदय। वार्तां तो अभवत्, तर्हि भवान् उक्तवान् कि अहं कुत्रापि न गच्छामि। कारणं किं भवान् कुत्रापि न गच्छति? कारणं बहवः उष्णं वायुः बहति। वायु बहति निस्सरति। मौसमेन अति उष्णम् अस्ति महोदय। आम् जानामि महोदय, बिहारे तो सम्यक्। तर्हि पाटलिपुत्रम् आगच्छति कि न आगच्छति महोदय? पाटलिपुत्रम् अहं परह्यः दिवसे गतवान्। ह्यः पाटलिपुत्रम् आगतवान् भवान्? हाँ, अस्तु महोदय। महाविद्यालये कदा गमिष्यति? महाविद्यालये यदा आरम्भं भविष्यति तदा अहं गमिष्यामि। सम्यक् महोदय, आरम्भं भविष्यति तर्हि तो गमिष्यामि। इदानीं तो अवकाशः चलति महाविद्यालये। अस्तु महोदय, इदानीं तु अवकाशे चलति। भवान् कस्मिन् वर्गे पठति महोदय? अहम् आचार्यवर्गे पठामि। महाविद्यालयस्य नाम किम् अस्ति? मम महाविद्यालयस्य नाम राजकीय संस्कृत महाविद्यालय काजीपुरम पटना अस्ति। राजकीय संस्कृत महाविद्यालयस्य प्रधानाचार्य महोदयस्य नाम किम् अस्ति?
राजकीय महाविद्यालयस्य प्रधानाचार्य महोदय नाम माननीय श्री डॉक्टर मनोज कुमार झा अस्ति। मनोज महोदय भवान् जानाति किम्? अस्तु महोदय, जानाति जानाति। भवान् जानाति? अस्तु अस्तु। मम महाविद्यालयस्य अपि प्रधानाचार्य मनोज महोदय अस्ति। कारणं अस्तु यत् महोदय। अहमपि भवतः महाविद्यालये अहमपि पठामि। अस्तु महोदय। आं महोदय, भवान् भवान् मम सहपाठी अस्ति। मया सह मया सह मया सह सहपाठी उक्तवान् न? पाठं तर्हि भवान् पाठं मम कृतवान्। सहपाठी अस्ति। उत्तमं सम्यक्। मम मया सह पाठे अस्ति। तर्हि अग्रे वदतु, भवतः ग्रामस्य विष्णुमन्दिरं तत्र भवान् अद्य गतवान्? आं महोदय, अद्य अहं मन्दिरं गतवान्, शुभ समये वा सायङ्काले। प्रातःकाले कति वादने गच्छति भवान्? प्रातःकाले 5 वादने अहं मन्दिरं गच्छामि। सायङ्काले? सायङ्काले अपि 5 वादने, 5 वादन उपरान्त। अस्तु। प्रतिदिनं गच्छति? अस्तु महोदय, अहं प्रतिदिनं गच्छामि। ग्रामस्य मम समीपे अस्ति? पार्श्वे मम पार्श्वे भगवान विष्णु मन्दिरम् अस्ति। एषा जानामि। मम स्वाभिमानम् अस्ति महोदय। आम् आम्। ग्रामस्य म- समीपे अस्ति किम् मन्दिरम्? अ, अस्तु महोदय, मम ग्रामस्य समीपे राष्ट्रीय राजमार्गे अवस्थिते मम मन्दिरम् अस्ति। तद उपरान्ते मन्दिरम् उपरान्ते उत्तरवाहिनीं गङ्गाम् अस्ति महोदय। आम् आम् महोदय। गङ्गा नदी अपि अस्ति न तत्र? आं महोदय, आं। गंगा नदी अपि वर्तते मम ग्रामस्य समीपे। केवलम् अहं वदामि महोदय, तर्हि तो प्रश्नोत्तर न चलति। भवान् अपि पृच्छतु। मम कृते कोऽपि भवतः इच्छा अस्ति तर्हि पृच्छतु। नौबतपुर मण्डले नवतुर् मण्डलं नास्ति महोदय। प्रमण्डलम्। नौबतपुर ग्रामे आम्। नौबतपुर ग्रामे नगर निगम अस्ति वा ग्राम पंचायती अस्ति महोदय। नगर पंचायत अस्ति महोदय। कारणं यत् अस्ति नौबतपुरम् अस्ति, प्रखण्ड अस्ति। तर्हि नौबतपुर तत्रैव प्रखंड नौबत प्रखंड अस्ति। ग्राम पंचायत चलति और नगर पंचायत अपि चलति। भवान् स्वदिवसे किं किं कार्यक्रमस्य अस्ति? श्वः किं किं कार्यक्रमः अस्ति महोदयः वदामि। प्रातःकाले प्रतिदिनं यथा जागरणं करोमि तथा जागरणं भवति। तत्पश्चात् यथा मम शेड्यूल् चलति, प्रतिदिनं कार्यं भवति, तत्रैव विशेष नास्ति महोदय। विशेष अस्ति कि यदि समयः यदि सम्यक् भविष्यति तर्हि चिन्तयामि। इदानीं ग्रीष्म ऋतु अस्ति, उसमें वायुः चलति, तर्हि गृहात् कोऽपि 10 वादनपर्यन्तं कोऽपि न निर्गच्छति। अस्तु महोदय। 10 वादनतः 5 वादनपर्यन्तं कोऽपि गृहात् बहिः न गच्छति, यदि आवश्यकं कार्यं नास्ति तर्हि। अस्तु। किं भवान् ग्रामे कोऽपि नदी अस्ति वा मम वा नास्ति? मम ग्रामस्य समीपे महोदय कोऽपि नदी नास्ति, परन्तु नहर अस्ति। नहरं नामं किम् अस्ति महोदय? औरंगाबादतः पटनापर्यन्तं नहरम् अस्ति। आम् नहरम्। शृणोमि अहं कि प्राचीनकाले वायुः न महोदय, जलमध्ये चलति नाव चलति न? हम्म। प्राचीन समय चलति।
प्राचीन समय इदानीं न इदानीं न चलति। इदानीं केवलं तस्य समीपे मार्गौ निर्माणं भवति। मार्गं निर्माणं भवति, जलं निस्सरति नहर मध्ये, आमां जलमपि नास्ति महोदय। कृषिकार्यं भविष्यति भवति। नहर कोऽपि कार्यं न करोति महोदय, कृषिकार्यं हाँ? भवति। मोटर् अस्ति तर्हि कार्यं भवति। अच्छा, नहरस्य जलेन कोऽपि कार्यं न भवति। न भवति महोदय, तत्रैव जलं नास्ति। नाम अस्ति, नास्ति। नहर अस्ति, परन्तु जलं नास्ति। इदं चिन्ता विषयमस्ति महोदय। नहरम् अस्ति, जलं नास्ति। महोदय, दूरवाणीम् अस्ति, धनं नास्ति। आश्चर्यं, घोर आश्चर्यम्। अहं भवान् प्रार्थनां करोति कि भवान् नगर प्रधानस्य उक्त्वा किं किं शृणोतु। भवान् ग्रामे वाञ्छति। सः आगत्य पश्यति, परन्तु कार्यं न करोति। भवान् नेता नास्ति। अहं नेता नास्मि, परन्तु भवता सह मिलित्वा अहं नेता एकदा अहं भविष्यामि। अस्तु महोदय, धन्यवादः। जी धन्यवाद महोदय। अग्रे अनिल महोदय अपि करोति कि भवान् नेता निर्माणं भवतु। अस्तु अग्रे कः अस्ति वा का अस्ति, यः वार्ताम् इदानीम् इच्छति। मीरा महोदय। नमो नमः महोदय। नमो नमो महोदय। भवान् कथमस्ति? अहं सम्यक् अस्मि, भवती कथम् अस्ति? अहमपि सम्यक् अस्मि। स्वास्थ्यं सम्यक् अस्ति न? आं महोदय। ध्वनिः सम्यक् न आगतवती, तस्य कारणात् अहं पृच्छामि। आं महोदय, किञ्चित् स्वास्थ्य। भोजनम् अपचत्? भोजनम् अहं पचामि। भोजने बनामि। आमां भोजने किं किम् अस्ति? भोजन रोटिकाम्, ओदनं, सूपं, शाकं, परवलं शाकं। परवलस्य शाकम्। अस्तु। परवलस्य शाकम्। आं महोदय। आम्रं नास्ति भवत्याः गृहे? आम्रम् अस्ति, आम्रं न दधि अपि अस्ति। आम्रं खादति, खादामि। आम्रं खादामि। आम्रं मधुरम् अस्ति। महोदय, रात्रिकाले अपि दधि खादति? खादति। आं महोदय, ओदनं दधि, मिलित्वा खादति। ओदनम् अपि दधि। रात्रिकाले महोदय कोऽपि न खादति, दहि न खादति, दधि न खादति। उष्ण दिवसे अस्ति तर्हि। आमां सम्यक् महोदय। आं तर्हि आम्रम् अपि चलति। आम्रं कति मूल्यम् अस्ति महोदय? आम्रं 100 रूप्यकाणि अस्ति। 100? पाटलिपुत्रे 50 अस्ति, 50 रूप्यकाणि। वो आम मालदा आम्रम। गोपाल महोदय, भवतः समीपे अपि 50 भवति न? 50 रूप्यकाणि मूल्यम्। गोपाल महोदय, 50 अपि अस्ति। आमां तर्हि अग्रे किं चलति? आम्रम् इदानीम् अवशेषः अपि आम्रम् अस्ति। अवशेष न महोदय।
यदि अस्ति तर्हि प्रेषयतु, अहमपि आम्रम् इच्छामि, मम समीपे समाप्तः अभवत्, इदानीम् आम्रं नास्ति, आम्रम मम पार्श्वे आम्रं नास्ति, भवत्याः पार्श्वे यदि इदानीम् आम्रम् अस्ति तर्हि प्रेषयतु, अहं खादितुम् इच्छामि। अस्तु महोदय, प्रेषयतु। अहं न प्रेषयामि, भवती प्रेषयतु। अस्तु महोदय। मोबाइल को क्या कहते हैं? दूरवाणी दूरवाणी चलवाणी मध्ये अहं प्रेषयामि। प्रेषयामि शक्नोमि महोदय, प्रेषयामि शक्नोमि। अस्तु, गोपाल महोदय तो मम पार्श्वे अस्ति, गोपाल महोदय भवान् प्रेषयतु। अधुना अहम् आम्रं खादामि महोदय, भोजन मध्ये। अहं खादामि। अहमपि आपणं गच्छामि, तर्हि आपणं गत्वा अहमपि आम्रम् आनयामि, तर्हि अहमपि आम्रं खादामि, भवान् आं महोदय। भवान् आम्रं खादति तर्हि वदति अहम् आम्रं खादामि, तर्हि अहं न वदामि महोदय। अहं महोदय प्रतिदिनम् आम्रं खादामि। भवान् भोजनम् अभवत् वा न अभवत्? मम भोजनम् इदानीं न अभवत् महोदय, अहं भोजनं 10 वादने करिष्यामि, कक्षा समाप्ता भविष्यति। महोदय, भवान् ग्रामे उष्ण मौसम वर्तते। प्रश्नं करणीयं, भवतः ग्रामे उष्ण वर्णम्। भवतः ग्रामे उष्ण वर्तते। वातानुकूलित न अस्ति महोदय। महोदय, बिहारे प्रायः सर्वत्र एतेन प्रकारेण समयः अस्ति उष्ण। आं महोदय। महोदय, प्रतिदिनं कति वादने पठन पाठन प्रारम्भं कर्तुं तथा कति वादने पर्यन्तं कर्तुं कति होरा अभवत्? अहं वदतु महोदय। अस्तु, वदामि महोदय। प्रतिदिनं मम 8:30तः 9:00पर्यन्तं पाठनकार्यं भवति। यथा अहं 10मवर्गस्य 9मवर्गस्य छात्रान् पाठयामि, सायंकाले अपि 1 होरा पाठयामि, तदनन्तरम् 1 होरा पर्यन्तम् अधिकमपि संस्कृतकक्षाम् अन्तर्जालेन माध्यमेन भवति। यदि समयः मिलिष्यति तर्हि अहं पठामि, होरा न जानामि कि कति होरा पठामि, यदि समयः मिलिष्यति तर्हि अहं पठामि। अस्तु महोदय, चिन्ता मा कर्तुं। धन्यवाद महोदय। धन्यवादः। अग्रे का अस्ति यः वार्ताम् इच्छति? सरिता महोदय अभवत्, मीरा महोदय, गोपाल महोदय, अनिल महोदय। दीपा महोदय गृहात् बहिः अस्ति, सीमा महोदय अपि नास्ति। ममता महोदय कथम् अस्ति? अस्तु, एषा महोदय अपि नास्ति, तर्हि अद्य अत्रैव समाप्तं करिष्यामि, तर्हि आगामी दिवसे अपि कक्षां भविष्यति। अस्तु महोदय। नमो नमः, शुभरात्रि। नमः संस्कृताय शुभरात्रि। नमो नमः। नमो नमः।